यो मनसा वाचा यच्च पापं चिकित्सति तत्सर्वं रक्षसां देवी जहि शत्रूं दशता मम। कट्पट्जहि महाकृत्ये विधूमाग्निसमप्रवे देवदेवी महादेवी शत्रून् विनाशय। त्रिकालं रक्षणां देवी पठतां पापनाशनम् सर्वशत्रुक्षयकरं सर्वव्याधिविनाशनम्। इदं तु कवचं ज्ञात्वा जपेत् प्रत्यङ्गिरारुचम् सदलक्षं प्रजस्त्वापि तस्य विद्यान् सिद्ध्यति। मन्त्रस्वरूपा कवचम् एककालं।